श्रीमते रामानुजाय नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। नवप्रणवशोभितं नवकषायखण्डाम्बरं त्रिदण्डपरिमण्डितं त्रिविधतत्त्वनिर्वाहकं दयाञ्चितदृगञ्जलं दलितवादिवाग्वैभवं क्षमादिगुणसागरं शरणमेमि रामानुजं नमः सवाभ्यः। स्वामिरामानुज संस्कृताध्ययनकेन्द्रेण वाक्कौशलम् अभिवर्धयितुं प्रत्यममावस्यं सभेयं समायोज्यते। तदनन्तरमेव अमावस्यान्तरूपेण वैशाखमासे पूर्णिमान्तरूपेण ज्येष्ठमासे कृष्णे पक्षे अमावस्यायाम् अद्य षष्ठतमी वाग्वर्धिनी सभेयं समायोज्यते। अस्यां हि भवतां शमेषां हार्दिकं स्वागतं व्याहरामि। अनायका च नश्यन्ति इति क्षरणभयात् अन्येभ्यः कारणेभ्यश्च कार्यक्रमस्यास्य अध्यक्षविरुदम् अलङ्कर्तुं दिल्लीविश्वविद्यालयान्तर्गते श्यामाप्रसादमुखर्जी महिलामहाविद्यालये संस्कृतविभागे सहायकाचार्याः कलानिष्णाताः विद्यावाचस्पतयः शुक्लयजुर्वेदाचार्याः सामवेदाचार्याः सङ्गीतशिरोमणयः संगीतसरिता अखिल भारतीय गांधर्व महाविद्यालय मंडल मुंबई इत्यनेन संबद्धा तस्याः सचिवाः अर्वाचीन संस्कृत पत्रिकायाः प्रधान संपादकभूताः श्रीमन्तः आचार्यवर्याः डॉक्टर ऋषिराज पाठक महोदयाः विनिवेद्यन्ते यत् अध्यक्षविरुदम् अलङ्कुर्वन्तु इति। श्रीमन्तः आचार्यवर्याः। श्रीमतां अध्यक्षवर्याः अलङ्क्रियते। धन्यवादाः। वाचिकस्वागतं व्याहरामि समयानुगुण्येन स्थानानुगुण्येन च। तत्र श्रीमद्भ्यः आचार्यवर्येभ्यः कार्यक्रममिमम् अग्रेसरं कर्तुम् आज्ञां प्रार्थयामि। नूनं प्रारभ्यताम्। एतदनु प्रथमप्रवक्ता श्री अडगीय मडवालन् तं प्रति विनिवेदयामि स्वीयं विषयं प्रस्तौतु इति। प्रायेण ते उपस्थिताः किम्? उपस्थितः। ततश्च अग्रिमः प्रवक्ता भविष्यति श्री शिवम् ओझा, कृपया सज्जीभूय वर्ततामिति। अस्तु महोदय अडगीय मडवालन्। प्रस्तोतुः दृश्याङ्कनम् उद्घाटितं स्यात् इति मम निवेदनमस्ति। आम्, अस्तु अस्तु अस्तु, समीचीनम्। सर्वेभ्यः मत्प्रणामान् व्याहरामि। श्रीमते रामानुजाय नमः। अधुना भाट्टदीपिकातः प्रथमाध्याये चतुर्थपादे द्वादशं यत् वैश्वानराधिकरणमिति तदधिकृत्य किञ्चित् समयानुगुणं वक्तुमिच्छामि। इदानीं भाट्टदीपिकायां प्रथमाध्याये चतुर्थपादे एकादशमधिकरणं वैश्वदेवाधिकरणम् इति। तत्र वैश्वदेवशब्दस्य गुणसमर्पकत्वं वा उत नामधेयत्वं वा इति सन्दिह्य वैश्वदेवशब्दस्य नामधेयत्वमेव इति सिद्धान्तितं। तदुत्तरं द्वादशाधिकरणे वैश्वानराधिकरणे तावत् पूर्वपक्षे वैश्वानरशब्दस्य गुणविधित्वं निरूप्यते। अतः पूर्वाधिकरणेन अस्य अधिकरणस्य यः पूर्वपक्षः वर्तते तस्य प्रत्युदाहरणसङ्गतिः अत्र निगद्यते। अत्र विषयवाक्यमेवं वर्तते, वैश्वानरं द्वादशकपालं निर्वपेत् पुत्रे जाते इति। अनेन वाक्येन विश्वनरदेवताकः द्वादशकपालपुरोडाशद्रव्यकः निर्वपतिना लक्ष्यः यागः विधीयते। अत्र वैश्वानरं द्वादशकपालम् इति पदद्वयं वर्तते। अत्र वैश्वानरम् इति तद्धितान्तं पदम्। अत्र तद्धितेन तावत् विश्वनरदेवतायाः द्वादशकपालपुरोडाशस्य च सम्बन्धः अवगम्यते। सास्य देवता इति देवता तद्धितप्रत्ययः अत्र वर्तते इत्यतः द्रव्यदेवतासम्बन्धः अत्र प्रतीयते। द्रव्यदेवतासम्बन्धः तावत् यागादन्यस्यां क्रियायां न सम्भवति इति। अत्र तावत् यागः कल्प्यते,
परम् अत्र यागवाचकः शब्दः नास्ति। यजेत इत्यादि पदम् अत्र नास्ति, निर्वपेत् इत्येव वर्तते। तत्र निर्वपेत् इत्यस्य प्रकृत्यर्थः निर्वापः। निर्वापः इत्युक्ते तत्र हविषां पृथक्करणं। तत्र हविषु पृथक् कृतेष्वेव तैः हविर्भिः यागः निष्पद्यते इति अत्र निर्वपति धातोरेव यागलक्षकत्वम् अङ्गीक्रियते। तथा च निर्वपतिना लक्ष्यः यागः अत्र विधीयते इत्यङ्गीक्रियते। अधुना वैश्वानरं द्वादशकपालं निर्वपेत् पुत्रे जाते इत्यनेन विश्वनरदेवताकः द्वादशकपालपुरोडाशद्रव्यकः यागः विधीयते। द्वादशकपाल पुरोडाशः इत्युक्ते तत्र द्वादशसु कपालेषु संस्कृतः पुरोडाशः द्वादशकपालपुरोडाशः इति कथ्यते। अधुना इतः परं पञ्चवाक्यानि सन्ति। यदष्टाकपालो भवति गायत्र्यैव एनं ब्रह्मवर्चसेन पुनाति इति प्रथमं वाक्यं। तदुत्तरं यन्नवकपालः त्रिवृतैवास्मिन् तेजो दधाति, एवं यद्दशकपालः विराजैवास्मिन् अन्नाद्यं दधाति, यदेकादशकपालः त्रिष्टुभैवास्मिन् इन्द्रियं दधाति, यद्द्वादशकपालः जगत्यैवास्मिन् पशून् दधाति इत्येवं पञ्चवाक्यानि वर्तन्ते। तत्र अष्टाकपालादीनां गुणानां बोधनमपि क्रियते, तथा तेषां ब्रह्मवर्चसादि फलसम्बन्धः अपि बोध्यते। तदुत्तरम् अन्ते एकं वाक्यं वर्तते। यस्मिन् जाते एतामिष्टिं निर्वपति भूत एव स तेजस्वी अन्नादः इन्द्रियावि पशुमान् भवति इति। इदानीम् अत्र प्रथमपूर्वपक्षः एवं वर्तते। यदष्टाकपालो भवति, यन्नवकपालो भवति इत्यादि पञ्चवाक्यानि यानि सन्ति तेषु अष्टाकपालः, नवकपालः इत्यादि पदानि सन्ति। तैः तावत् अष्टत्वादि संख्या न समर्प्यते इति तैः उच्यते। नाम तत्र अष्टाकपालादि शब्दाः नामधेयभूताः इति तैः उच्यते। कुतः इत्युक्ते वैश्वानरं द्वादशकपालं निर्वपेत् इत्यत्र द्वादशकपालशब्दस्य कोऽर्थः इत्युक्ते द्वादशसु कपालेषु संस्कृतः पुरोडाशः अर्थः। तत्रैव द्वादशत्वसंख्या प्राप्ता। इदानीं कश्चन पुरोडाशः द्वादशसु कपालेषु संस्कृतः इत्युक्ते सः अष्टसु कपालेषु अपि संस्कृतः एव भवेत्। अतः तत्र द्वादशत्वसंख्यायाम् अष्टत्वसंख्यायाः अन्तर्भावात् अष्टत्वसंख्या अपि प्राप्ता इति कृत्वा अष्टाकपालः भवति इत्यत्र अष्टाकपालशब्देन अष्टत्वसंख्या वा उत अष्टाकपालपुरोडाशो वा विधातुं न शक्यते। गुणसमर्पणं तावत् अष्टाकपालपदेन नैव कर्तुं शक्यते। तथैव नवकपालादिपदैरपि गुणसमर्पणं नैव भवितुमर्हति इति कृत्वा अष्टाकपालादिपदानां नामधेयत्वं वैश्वानरयागस्य अष्टाकपालशब्दः नामधेयं, तथा नवकपालशब्दोऽपि एवं दशकपालशब्दोऽपि इति अत्र कथ्यते। तत्रापि एकः अवान्तरभेदः वर्तते। इदानीं तत्र एवं कथ्यते, यद्यपि अष्टत्वसंख्या द्वादशत्वसंख्यायाम् अन्तर्भूता इति तत्र द्वादशकपालशब्देनैव अष्टत्वसंख्या प्राप्ता। परं कथं प्राप्ता इत्युक्ते अष्टत्वसंख्या स्वरूपेण प्राप्ता। तत्र परिच्छेदकत्वेन द्वादशत्वसंख्या एव प्राप्ता। तत्र द्वादशसु कपालेष्वेव पुरोडाशः संस्कृतः भवति। स एव अष्टस्वपि कपालेषु संस्कृतः इत्युक्ते तस्य एकः अंशः अष्टसु कपालेषु संस्कृतः इत्यर्थः। परं तत्र परिच्छेदकत्वं द्वादशत्वसंख्यायाः एव स्वीक्रियते इति अष्टत्वसंख्या परिच्छेदकत्वेन न प्राप्ता। अतः अष्टत्वादिसंख्यानां परिच्छेदकत्वेन प्रापणार्थम् अष्टाकपालादिपदानि सन्ति इति अष्टाकपालादिपदानां गुणसमर्पकत्वं सम्भवति इत्यपि केचन कथयन्ति। अतः अष्टाकत्वम् इति गुणः वा समर्प्यते। तत्र अष्टत्वगुणसमर्पणपक्षे तु अष्टत्वं तु कपालेषु अन्वेति, तद्वारा कपालसंस्कृतपुरोडाशेषु तद्वारा तद्द्रव्यकयागे इत्येवम्। अथवा अष्टाकपालशब्देन साक्षात् अष्टाकपालद्रव्यस्यैव विधाने
तस्य तु साक्षात् तद्द्रव्यकयागे सम्बन्धः भवति इत्येवं तत्र प्रथमः पूर्वपक्षः। तत्र एवं कथ्यते यद्12कपालः तत्र वैश्वानरं 12कपालं निर्वपेत् पुत्रे जाते इति प्रारभ्यते। तदनन्तरं यस्मिन् जाते एतामिष्टिं निर्वपति इति तत्र अन्तिमं वाक्यम्। एवं च तत्र पुत्रे जाते इति प्रारम्भः, यस्मिन् जाते इति तत्र उपसंहारः। एवं उपक्रम उपसंहारयोः पुत्रजननरूपनिमित्तविषयकत्वं वर्तते। एक एव विषयः इत्यतः तत्र एकवाक्यत्वं प्रतीयते। उपक्रमस्य उपसंहारस्य च एकविषयत्वेन तत्र सर्वेषां वाक्यानाम् एकवाक्यत्वं प्रतीयते। अतः इदानीं वैश्वानरं 12कपालं निर्वपेदिति वाक्ये 12कपालपुरोडाशः विहितः, सः उत्पत्तिशिष्टः भवति। तथा अष्टाकपालादिपुरोडाशाः उत्पन्नशिष्टाः भवन्ति इति तत्र उत्पत्तिशिष्टस्य प्राबल्यम् उत्पन्नशिष्टानां दौर्बल्यम् इति एवं नैव वक्तुं शक्यते। सर्वेषामपि एकवाक्यत्वात् तत्र सर्वेपि उत्पत्तिशिष्टाः एव। 12कपालपुरोडाशोऽपि उत्पत्तिशिष्टः, तथा अष्टाकपालादिपुरोडाशाः अपि उत्पत्तिशिष्टाः एव इत्यतः तत्र सर्वेषां विधानम् उपपद्यते। एकस्मिन्नेव वैश्वानरयागे सर्वेषां विकल्पेन विधानम् उपपद्यते। तत्र उत्पत्तिशिष्टस्य गुणस्य कुत्रचित् निवेशे सति उत्पन्नशिष्टानां निवेशः न सम्भवति इति कथ्यते। यथा तत्र वैश्वदेव्यामिक्षा इति तत्र आमिक्षायाः उत्पत्तिशिष्टायाः निवेशे सति वाजिनस्य उत्पन्नशिष्टस्य निवेशः नाङ्गीक्रियते, तत्र नास्ति इति कथ्यते। एवं प्रथमपूर्वपक्षः। तदुत्तरं द्वितीयपूर्वपक्षः कथ्यते। इदानीं तत्र एकवाक्यत्वमपि मास्तु, तथापि तत्र यस्मिन् जाते इति उपसंहारे वर्तते, पुत्रे जाते इति उपक्रमे वर्तते। तत्र एकवाक्यत्वं नाङ्गीक्रियते चेदपि वैश्वानरं 12कपालं निर्वपेदिति उपक्रमवाक्ये तावत् 12कपालपुरोडाशः नैव विधीयते, अपि तु यद्12कपालो भवति इति वाक्येषु यदन्तिमं वाक्यं तत्रैव 12कपालपुरोडाशः विधीयते। अतः सर्वे एव उत्पन्नशिष्टाः एव। अष्टाकपालादि 5 पुरोडाशाः अपि उत्पन्नशिष्टाः एव इति कृत्वा समप्राबल्यात् सर्वेषामपि विधानम् उपपद्यते इति द्वितीयपूर्वपक्षः। तृतीयपूर्वपक्षस्तु इदानीं यदष्टाकपालः भवति गायत्र्या एव एनं ब्रह्मवर्चसेन पुनाति इति प्रत्येकस्मिन्नपि वाक्ये किञ्चित् फलं श्रूयते। ब्रह्मवर्चः इति एकं फलं, पशुः इति एकं फलम्, इन्द्रियम् इत्येकं फलम्, एवं तत्तद्वाक्ये तत्तत् फलं श्रूयते। अतः तत्तत् फलोद्देशेन अष्टाकपालादि गुणाः एव विधीयन्ते। अष्टाकपालरूपः गुणः, नवकपालरूपगुणः, दशकपालरूपगुणः इत्येवं तत्तद्गुणाः एव ब्रह्मवर्चसादिरूपफलोद्देशे प्रकृतस्य वैश्वानरयागस्य आश्रयत्वमात्रं कल्प्यते इति तृतीयपूर्वपक्षः। तत्र सिद्धान्तस्तु एवं कथ्यते, सर्वेषां वाक्यानाम् एकवाक्यत्वं सम्भवति चेत् तदेव स्वीकार्यं। वाक्यानि परस्परभिन्नानि इति नैव अङ्गीकार्यं। तत्र उपक्रमे पुत्रे जाते इति श्रूयते, उपसंहारे यस्मिन् जाते इति श्रूयते। ततः पुत्रजनन निमित्तं तावत् उपक्रम उपसंहारयोः तुल्यम् इति कृत्वा एकविषयत्वेन एकवाक्यत्वम् अवश्यम् अङ्गीकार्यं। तथा च तत्र यद् उपक्रमवाक्यं वर्तते, वैश्वानरं 12कपालं निर्वपेत् पुत्रे जाते इति, तेन वैश्वानरयागः विधीयते। तदुत्तरं यानि पञ्चवाक्यानि सन्ति, किञ्च तत्र अन्तिमं यद्वाक्यं वर्तते तत्सर्वस्य अर्थवादत्वं स्वीक्रियते। तत्र सर्वेषां वाक्यानां स्तुतिपरत्वं स्वीक्रियते। नाम सर्वैरपि वाक्यैः प्रकृतः वैश्वानरयागे एव स्तूयते इति उच्यते। कथं स्तूयते इत्युक्ते, इदानीम् अष्टाकपालादिपदानि सन्ति, अष्टाकपालः, नवकपालः इत्यादि पदानि सन्ति। तैः तावत् अष्टाकपालः इत्युक्ते तत्र 12कपालपुरोडाशस्य एकः अंशः, तद् नवकपालः इत्युक्ते सोऽपि
नवसु कपालेषु संस्कृतः द्वादशकपालपुरोडाशस्य एकः अंशः। अत्र एकैकस्यापि अंशस्य एकैकफलसाधनत्वं कथ्यते। अष्टाकपालश्चेत् सः ब्रह्मवर्चो रूपं फलं साधयति। नवकपालम् इत्युक्ते तत् तेजोरूपं फलं साधयति इति एकैकफलसाधनत्वम् एकैकस्य अंशस्यैव कथ्यते। एवम् अंशस्यैव एकैकफलसाधनत्वं सम्भवति चेत् अंशविशिष्टस्य अवयविनः सर्वफलसाधनत्वं सिद्ध्यति इत्येवं रीत्या अत्र द्वादशकपालपुरोडाशस्य सर्वफलसाधनत्वं सिद्ध्यति इति द्योतयन् प्रकृतस्य यागस्य स्तुतिः समर्प्यते। एवं च तत्र अष्टाकपालपदस्य वस्तुतः कुत्र शक्तिः वर्तते इत्युक्ते यः पुरोडाशः अष्टसु कपालेषु संस्कृतः अवयवी यः वर्तते पुरोडाशः तत्रैव शक्तिः। परं प्रकृतस्थले अष्टाकपालपदस्य कुत्र प्रयोगः इत्युक्ते द्वादशकपालपुरोडाश अंशभूते प्रयोगः। कथमयं प्रयोगः उपपद्यते इत्युक्ते अत्र गौण्यावृत्त्या अष्टाकपालः यः अंशः वर्तते तत्र प्रयोगः। इदानीम् अष्टत्वाश्रय कपालश्रपितत्वम् इति सादृश्यं वर्तते। नाम यः पुरोडाशः अष्टसु कपालेषु संस्कृतः तादृश पुरोडाशस्य संस्कारकाः ये कपालाः सन्ति तेषामपि अष्टत्वं वर्तते। अष्टत्वाश्रय कपालश्रपितत्वम् इति सामान्यः अयं वर्तते। अयं तावत् अष्टाकपालपुरोडाशेऽपि वर्तते अंशभूते अष्टाकपालेऽपि वर्तते इति कृत्वा गौण्यावृत्त्या अत्र अंशभूतः अष्टाकपालः अष्टाकपालपदेन बोध्यते। तद्वारा अत्र अवयवी द्वादशकपालपुरोडाशः लक्ष्यते। तद्वारा अत्र प्रकृतः वैश्वानरयागः स्तूयते इति कथ्यते। तथा च यदष्टाकपालः गायत्र्या एव एनं ब्रह्मवर्चसेन पुनाति यन्नवकपालः त्रिवृतैवास्मिन् इत्यादि वाक्यानि तावत् वैश्वानरयागस्तुतिपराण्येव इति अष्टाकपालादिपदानां गुणविधायकत्वं नास्ति इति अत्र सिद्धान्तितम्। एतावदुक्त्वा विरमामि। प्रणामाः। श्रीमते रामानुजाय नमः। धन्यवादाः महोदयाय। एतदनु प्रवक्ता श्री शिवम् ओझा तं प्रति विनिवेदयामि स्वीयं विषयं प्रस्तौतु इति। ततश्च अग्रिमः प्रवक्ता भविष्यति श्री रत्नेश कुमार दुबे, कृपया सज्जीभूय वर्ततामिति। सम्प्रति शिवम् ओझा महोदय स्वविषयं प्रस्तौतु। प्रायेण मन्ये ते न सन्ति अत्र। अग्रिमः स्यात्। अग्रिमः। आम् आम् अग्रिमः रत्नेशकुमार दुबे महोदयः वर्तते। इतः परं सुश्री प्रतीक्षा त्रिपाठी कृपया सज्जीभूय वर्तताम्। रत्नेशस्य ध्वनिर्न श्रूयते। ध्वनिविस्तारक म्यूट् वर्तते तेषाम्। इदानीं ध्वनिः श्रूयते वा? आं श्रूयते श्रूयते। हरि आम् आम्। ध्वनिः श्रूयते वा? अस्तु। श्रूयते। नमो नमो नमः। नमः सभाभ्यः सभापतिभ्यश्च। तत्र लक्ष्मीनाथसमारम्भां नाथयामुनिमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे श्रीगुरुपरम्पराम्। अद्य अस्माकं मम नाम रत्नेशकुमार दुबे। अद्य अस्माकं विषयः वर्तते वेदान्तदर्शन अनुसारेण अनुबन्धचतुष्टयम्।
यत्र यत् किमपि अस्माभिः क्रियते तत्र सर्वत्र अनुबन्धचतुष्टयस्य आवश्यकता भवत्येव। यतोहि कार्यात् प्रागेव विचारणीयं भवति यत् कार्यं मया क्रियते तस्य कार्यस्य योग्यता अस्माकम् अन्तरे वर्तते न वा, अस्य कृते अनुबन्धचतुष्टयस्य आवश्यकता भवति। तथा च अनुबन्ध शब्दस्य अर्थः न्यायदृष्ट्या व्याकरणदृष्ट्या तथा च धर्मशास्त्रदृष्ट्या बहवः वर्तते। अर्थात शास्त्रदृष्ट्या अनुबन्ध शब्दस्य यः अर्थः वर्तते तस्य वैभिन्यता अस्माभिः दृश्यते एव। यथा अस्माकं व्याकरणशास्त्रे वर्तते अनुबन्ध शब्दस्य अर्थः इत्संज्ञायोग्यत्वम् अनुबन्धत्वम् इति सामान्यतया अर्थः वर्तते। तथैव पाणिनि विरचित व्याकरणशास्त्रे सूत्रमाध्यमेन यदा अस्य सिद्धिर्क्रियते तर्हि अनुबध्यते अनेनेति अनुबन्धः। अनुपसर्गपूर्वक बन्धधातोः करणे घञ् प्रत्ययः कृते सति अस्य शब्दस्य निष्पत्तिर्भवति। यथा अस्माकं व्याकरणशास्त्रे करणार्थे लिट् प्रत्ययः वर्तते तथैव करणार्थे अत्र घञ् प्रत्ययः वर्तते। तत्र यदा करणार्थे प्रत्ययः भवति तस्य भावः भवति साधनरूपः। यथा व्याकरणशास्त्रे करणे घञ् वर्तते तर्हि किं भवति, साधु असाधु शब्दानां यः परिज्ञानं कारयति तद् व्याकरणं भवति। एव अर्थात् यथा वेदान्तसारे अनुबन्ध शब्दः यदा क्रियते अस्य अर्थः क्रियते चेत् किं भवति, अस्माकं तत्र अनुबन्धो नाम यत्र लिखितं वर्तते वेदान्तसारे तत्र अनुबन्धो नाम अधिकारी विशेषसम्बन्धप्रयोजनं सः एव प्रहितव्यं भवति। अर्थात अधिकारी संबंध प्रयोजनं यदि चत्वारः अवयवाः सन्ति अनुबन्धस्य वेदांत दर्शनेन सः यथा चतुष्टय शब्दः वर्तते तत्र अनुबन्ध शब्दस्य अर्थः वर्तते अनन्तरम् आगच्छति चतुष्टय शब्दस्य। तत्र चतुर्शब्दात् संख्यायाः अवयवे अनेन सूत्रेण तय प्रत्ययः भवति। विग्रह लौकिक विग्रह क्रियते चेत् तर्हि चत्वारः अवयवाः यस्य इति चत्वारः अवयवाः यस्य सः चतुष्टयः। यथा मुनित्रयं शब्दः वर्तते तत्रापि त्रिशब्दात् तय प्रत्ययः अयः कृते सति त्रयः शब्दः निष्पद्यते। तत्र त्रयाणां मुनीनां समाहारः त्रयः अवयवाः यस्य तत्र किं भवति, त्रया अवयवाः अनेन माध्यमेन त्रयाणां मुनीनां ग्रहणं भवति। पाणिनि कात्यायन पतञ्जलि तत्रापि अत्रापि चतुष्टय शब्देन अधिकारी विषय संबंध प्रयोजनानि एतेषां शब्दानां ग्रहणं भवति। इदानीं वर्तते अस्माकं वेदान्तसारे अधिकारी शब्दस्य यः अर्थः सन्निहतः वर्तते, लिखितं वर्तते विधिवत् अधीत वेद अधिकारी तु विधिवत् अधीत वेदांगत्वेन आपाततो अधिगत अखिल वेदार्थोऽस्मिन् जन्मनि जन्मान्तरे वा काम्य निषिद्ध वर्जन पुरुषस्करं नित्य नैमित्तिक प्रायश्चित उपासना अनुष्ठानेन निर्गत निखिल कलमशतया नितांत निर्मल स्वान्तः साधन चतुष्टय संपन्ना प्रमाता। तत्र विधिवत अधीत वेदांगत्वेन या इयं पंक्ति वर्तते अस्याः पंक्त्याः भावः वर्तते यह पुरुषः सामा विधि अर्थात विधि नियम पूर्वक वेदस्य तथा वेदांगस्य सामान्य रूपेण अस्मिन् जन्मनि वा प्राग जन्मनि सामान्यतया वेद वेदांगस्य अर्थः सः जानाति। अर्थात वेदांगम शिक्षाकल्प निरुक्त व्याकरण ज्योतिष छंद एते वेदांगानि सन्ति वेदस्य तत्र विधिवत अधीत वेदांगत्वेन आपाततो अधिगत अखिल वेदार्थोऽस्मिन् जन्मनि जन्मान्तरे वा काम्य निषिद्ध वर्जन अर्थात काम्य कर्माणि यानि सन्ति तथा च निषिद्ध कर्माणि यानि सन्ति तेषां सः त्यागः करोति अथवा कृतवान् अस्ति। इदानीं जिज्ञासा समुत्पद्यते काम्य कर्माणि कानि सन्ति। तत्तु काम्य कर्माणि यथा स्वर्गादिष्ट साधनानि तत्र वेदान्तसारे यत् लिखितं वर्तते स्वर्गादिष्ट साधनानि ज्योतिष्ठोमादीनि अर्थात ये येन कर्मणा स्वर्गस्य प्राप्तिर्भवति।
सः स्वर्गादिष्ट साधनानि तानि सर्वाणि कर्माणि काम्यकर्माणि भवन्ति। यथा अस्माकं वेदान्तसारे यत् निगदितं वर्तते, अनन्तरं वर्तते निषिद्धकर्माणि। निषिद्धकर्माणि सन्ति नरकादि अनिष्ट साधनानि, येन कर्मणा नरकस्य प्राप्तिर्भवति। यथा ब्राह्मण हननादीनि अर्थात ब्राह्मण निंदा, वेद निंदा, केन प्रकारेण अस्माकं कृते नरकस्य द्वारम् उद्घाटितं भवति, तत् निषिद्धकर्माणि भवन्ति। तत्र काम्यकर्माणि निषिद्धकर्माणि यानि सन्ति तानि सर्वाणि त्यक्तानि भवन्ति, अर्थात तेषां त्यागम् अवश्यमेव करणीयम्। अतः काम्य निषिद्ध वर्जन पुरुषः सर्व नित्य नैमित्तिक काम्य निषिद्ध एतस्य एतानि कर्माणि त्यक्तानि भवन्ति, किन्तु यत् नित्य नैमित्तिक प्रायश्चित उपासना अनुष्ठान उपासना कर्माणि सन्ति तेषां सर्वेषां कर्मणा अवश्यमेव कर्तव्यम्। यथा नित्यानि कर्माणि सन्ति, नित्यानि अकरणे प्रत्यवाय साधनानि इति वेदान्तसारे लिखितं वर्तते, सन्ध्यावन्दनादीनि च। तत्तु अस्माकं ब्रह्मणा प्रमुखं कर्तव्यं भवति सन्ध्यावन्दनम् एव। किन्तु सन्ध्यावन्दनं क्रियते चेत् तर्हि तस्य न किमपि फलम् अस्माभिः प्राप्यते, केवलं कर्तव्यं वर्तते, यत् अस्माकं दायित्वं भवति। तथैव ब्राह्मणः यद् दायित्वं वर्तते तत् प्रथमं दायित्वं भवति सन्ध्यावन्दनम्। अतः नित्यान्, किन्तु यदा न कर्तव्यं चेत् तर्हि पापस्य द्वारम् उद्घाटितं भवति। अर्थात् नित्यानि कर्माणि यदा न क्रियते चेत् तर्हि अस्माकं कृते पापस्य उद्घाटनं भवति, अर्थात् पापम् एकत्रितं भवति। किन्तु यदा क्रियते चेत् तर्हि न किमपि फलं। कारणं वर्तते ब्राह्मणः कर्तव्यम् एव वर्तते सन्ध्यावन्दनम्। अनन्तरं वर्तते नित्यानि नैमित्तिक कर्माणि। नैमित्तिक कर्माणि किं भवति? पुत्र जन्माद्य अनुबन्धीनि जातिष्ट्यादीनि। इदानीं जिज्ञासा उत्पद्यते यत् पूर्वं काम्य कर्म निषिद्धं वर्तते, तर्हि पुत्र जन्माद्य अत्र पुनः लिखितं वर्तते। पुत्र जन्मना कृते यदा किमपि कर्मं क्रियते चेत् तर्हि तदपि काम्य कर्म एव वर्तते। तत्र स्पष्टरूपेण तत्र लिखितं वर्तते यत् पुत्र जन्माद्य अनन्तरं यदा कस्यचित् गृहे पुत्रस्य प्राप्तिर्भवति तदनन्तरं तस्य निमित्तं यानि कर्माणि आवश्यकानि भवन्ति तानि सर्वाणि कर्तव्यानि। अर्थात् पुत्र जन्माद्यन् अनन्तरं यत् कर्म शास्त्रे निगदितं वर्तते तस्य अवश्यमेव कर्तव्यं भवति, तानि सर्वाणि कर्माणि कर्तव्यानि भवन्ति। अनन्तरं वर्तते नित्यनैमित्तिक प्रायश्चित कर्माणि। प्रायश्चित कर्माणि किं वर्तते? पापक्षय साधनानि। यथा भोजनस्य कृते वयं सर्वे भोजनं कुर्मः, भोजनस्य कृते या व्यवस्था भवति तस्यां व्यवस्थायां बहवः त्रुटिपूर्वक यथा अस्माकं संज्ञाने भवति न वा, येन केन प्रकारेण पापं भवत्येव। अतः तेषां निवारणाय तेषां यानि पापानि त्रुटिरूपेण भवन्ति, अर्थात् अस्माकं संज्ञाने न भवति, तेषां निवारणाय प्रायश्चित कर्माणि भवन्ति। तत्तु वेदान्तसारे तु केवलं चान्द्रायणादीनि केवल एकशब्देन एव सङ्केतः प्रदत्तः वर्तते। किन्तु यदा अस्य चान्द्रायण व्रतस्य बहवः नियमाः सन्ति, यदा विस्तृतरूपेण अध्ययनं क्रियते चेत् चान्द्रायणं व्रतस्य ज्ञानं भवति। अर्थात् पापक्षयार्थं चान्द्रायणं व्रतं भवति। यत् अस्माकं कृते बहूनि पापानि सन्निहितानि भवन्ति तदानीं चान्द्रायणं व्रतं क्रियते चेत् तर्हि पापस्य निवारणं भवति। तानि सर्वाणि प्रायश्चित कर्माणि भवन्ति। एतानि सर्वाणि कर्माणि अवश्यमेव कर्तव्यानि भवन्ति। अनन्तरं वर्तते प्रायश्चित उपासना कर्माणि। उपासना कर्माणि यत् अस्माकं वेदान्तसारे लिखितं वर्तते सगुण ब्रह्म विषय मानस व्यापार रूपाणि। तत्र ब्रह्मणा तो निर्गुणमेव वर्तते, अत्र सगुणं लिखितं वर्तते, अर्थात् गुणेन सहिता, निर्गुणं गुणेन रहितं। तत्र सगुण ब्रह्म विषय मानस व्यापार यत् लिखितं वर्तते तेषां चिन्तनं वर्तते। अर्थात्
सगुण ब्रह्मणा सर्वस्मिन् काले अस्माकं मस्तिष्के ध्याने चिन्तनं स्यात् तेषां चिन्तनं ध्यानम् अवश्यमेव कर्तव्यमेव। तथा च शाण्डिल्य विद्यायाः कृते उपनिषदे लिखितं वर्तते। संपूर्ण पंक्ति वर्तते अस्य कृते। शाण्डिल्य का विद्या वर्तते यत् एकरस अर्थात धर्मातीतः वर्तते। ईश्वरः यत् वर्तते सः सर्व धर्मातीतः भवति, एको रसः भवति। स एव शाण्डिल्य विद्यायाः अन्तरे एते सर्वे समागच्छन्ति। उपासनानि कर्माणि भवन्ति, तानि सर्वाणि कर्तव्यानि भवन्ति। यत् किन्तु अन्ते यत् लिखितं वर्तते निर्गत निखिल कलमशतया नितान्त निर्मल स्वान्तः साधन चतुष्टय संपन्न। यत् निषिद्धानि कर्माणि काम्ये निषिद्ध एतानि कर्माणि त्यक्तानि भवन्ति, अनन्तरं नित्य नैमित्तिक प्रायश्चित कर्माणि कर्तव्यानि भवन्ति। तत्र येन कर्मणा अस्माकं कृते को लाभः तत्र अन्ते लिखितं वर्तते निर्गत निखिल कलमशतया नितान्त निर्मल स्वान्तः। अर्थात अस्माकं नितान्तं निर्मलं स्वान्तः अर्थात अंतःकरणं यस्य च अस्माकं अंतरं शुद्धं स्वच्छं निर्मलं तदैव भविष्यति यदा नित्य नैमित्तिक प्रायश्चित उपासना यानि कर्माणि प्रत्येक दिनानि भविष्यन्ति। अर्थात अस्माकं दिनचर्यायां भविष्यति तदैव अस्माकं अंतःकरणं नितान्त निर्मल स्वान्तः एव भविष्यति। तथा च निर्गत निखिल निर्गतानि निखिलानि कलमशानि यस्य सः निर्गत निखिल कलमशा तया निर्गत निखिल कलमशतया। अर्थात येन कर्मणा अस्माकं अंतरे यानि कलमशानि भवन्ति तानि सर्वाणि पतन्ति। तथा च यानि अस्माकं अंतरे अज्ञानता भवति सः अपि अनेन माध्यमेन तस्य दूरीकरणं भवति। अन्ते वर्तते साधनानां चतुष्टयं साधन चतुष्टयम्। यम जिज्ञासा उत्पद्यते साधन चतुष्टयम् नाम किं? तत्र लिखितं वर्तते साधन चतुष्टयं नाम वर्तते यथा नित्यानित्य वस्तु विवेकः, इह मूत्रार्थ फल भोग विराग समाधि शक तथा च मुमुक्षत्वम्। एतानि अस्माकं साधन चतुष्टयानि सन्ति। तत्र प्रथमं साधनं वर्तते नित्यानित्य वस्तु विवेकः। अस्य को भावः, कः अर्थः? तत्र वेदांत सारे यत् लिखितं वर्तते नित्यानित्य वस्तु विवेकस्तावत् ब्रह्मैव नित्यं वस्तु ततो अन्यत् अखिलम् अनित्यम् इति विवेचनम्। अर्थात ब्रह्मणा ब्रह्मैव नित्यं वस्तु वर्तते ततो अन्यत् अखिलम्। हरि ओम् महोदय, किंचित हरि ओम् किंचित संक्षिप्यताम् इति कामये। किंचित आम् आम् संक्षिप्यताम् इति। आम् महोदय, धन्यवादः। संक्षिप्तमाध्यमेनैव वदामि इदानीं। यत् नित्यानित्य वस्तु विवेकः यत् वर्तते अर्थात ब्रह्मैव नित्यं वस्तु यत् प्रमाणमाध्यमेन परिज्ञानं क्रियते चेत् तर्हि नित्यानित्य वस्तु विवेकः भवति। अनन्तरं वर्तते इहामूत्रार्थ फलभोग विरागात्। ऐहिका नाम स्रकचंदन वनितादि विषय अर्थात इह अर्थात अस्मिन् लोके, अमुत्र अर्थात परलोके, उभयत्र यत् कर्मजन्यतया अस्माभिः प्राप्यते। यथा स्वर्गे यदा परलोके वयं गमिष्यामः चेत् तर्हि अमृतादि विषय भोगाः सन्ति, तेऽपि सर्वे कर्मणा एव अस्माभिः प्राप्यते। तथा च अस्मिन् लोके ये भोगविलासाः सन्ति ते सर्वे कर्मजन्यतया एव अस्माभिः प्राप्यते। अस्य भावः वर्तते इहमूत्रार्थ फल भोग विराग अर्थात कर्मजन्यतया यत् किमपि अस्माभिः प्राप्यते तत्सर्वम् अनित्यत्वम् एव वर्तते। अर्थात ते सर्वे अनित्याः। अतः तेषां प्रति अर्थात तं प्रति अस्माकं विरतिः स्यात्। तदा उच्यते कीदृशी विरतिः स्यात्? लिखितं वर्तते यत् वदाम् आमुष्मिकाणाम् अर्थात यदा अन्नस्य ग्रहणम् अंतरे भवति तदानीं मुखात् यदा निसरति तं दृष्ट्वा यादृशी दृष्टि अस्माकं भवति, यादृशी विरतिः भवति, तादृशी विरति भोगविलासं प्रति भवेत् यत् कर्मजन्यतया अस्माभिः प्राप्यते। अतः अनन्तरं वर्तते समाधिशक्।
समादेस्तु तत् लिखितं वर्तते समस्तावत् श्रवणादिव्यतिरिक्तविषयेभ्यः मनसः निग्रहः अर्थात् श्रवणमनननिधिध्यासनम् एतेषां विषयम् अतिरिच्य सर्वं प्रति मनसः निग्रहः स्यात् अर्थात् मनः स्थिरं भवेत्। अनन्तरं वर्तते शमः दमः किं भवति बाह्येन्द्रियाणां तद्व्यतिरिक्तविषयेभ्यो निवर्तनम् अर्थात् बाह्येन्द्रियस्य श्रवणमनननिधिध्यासनं यद् विषयं वर्तते तम् अतिरिच्य अस्माकं मनः निवर्तनम् अर्थात् तं प्रति विरतिः स्यात् अन्यत् विषयं प्रति न स्यात् न भवेयुः इति अस्माकं दमः। तत् रतिः किं भवति यत् पूर्वम् अस्माभिः मनसः निग्रहः कृतः वर्तते तं निग्रह एव स्यात् पुनः अन्यत् विषयं प्रति अस्माकं मनसि जिज्ञासा न उत्पद्यते न उत्पादनीयं यथा यं विषयं प्रति वयं पूर्वं निग्रहं कृतवान् तं विषयं प्रति पुनः जिज्ञासा न उत्पद्यते यथा कि अयं भोगः करणीयः तथा अनन्तरं वर्तते तितिक्षा यथा तितिक्षा विषये लिखितं वर्तते शीतोष्णादिद्वन्द्वसहिष्णुता तितिक्षा तत्र यथा जयः भगवद्गीतायामपि लिखितं वर्तते सुख दुःखे समे कृत्वा लाभालाभो जयाजयौ ततो युद्धाय युज्यस्य नैवं पापम् अवाप्स्यसि अर्थात् अस्माकं कृते जयः पराजयः लाभः हानिः उष्णः शीतः एतेषां समेषाम् अवस्थायां समान मनः स्थितिः तथा च समान भावना अस्माकं स्यात् स भवति तितिक्षा। तथा च श्रद्धा किं भवति गुरुपदिष्ट वेदांत वाक्येषु विश्वासः अर्थात् गुरुणा यत् उपदिष्टं तथा वेदांत वेदे यत् निगदितं वर्तते तेषु सर्वेषु उपरि अस्माकं संपूर्ण विश्वासः स्यात् स एव श्रद्धा। अतः श्रद्धा तथा एकः शब्दः विस्मृतः मया समाधानं तथा निग्रहीतस्य श्रवणादौ तदनुगुणविषये च समाधये समाधानम् अस्य भावः किं वर्तते यत् अस्माकं निग्रहीतस्य अर्थात् यस्मिन् विषये अस्माभिः निग्रहः क्रियते कृतः वर्तते निग्रहीतस्य श्रवणादौ तदनुगुणविषये अर्थात् तस्मिन् विषये अस्माकं मनः भवेत् अर्थात् तं प्रति सर्वेषां कार्यरतः भवेत् यस्मिन् विषये निग्रह वर्तते अर्थात् निग्रह क्रमेण प्रचलति अयं भावः वर्तते। एवं भूतः प्रमाताधिकारी यत् उपदेशशास्त्री अयं ग्रन्थः वर्तते तत्र लिखितं वर्तते प्रशान्तचित्ताय जितेन्द्रियाय च प्रहेणदोषाय यथोक्तकारिणे गुणान्वितायानुगताय सर्वदा प्रदेयमेतत् सकलं मुमुक्षते। अस्य भावः किं वर्तते प्रशान्तचित्ता यस्य चित्तं शान्तं वर्तते जितेन्द्रियः जितः इन्द्रियः येन सह जितेन्द्रियः अर्थात् यः आत्मनः इन्द्रियं प्रति विजयं प्राप्तवान् अनन्तरं प्रहेणदोषाय अर्थात् यः संपूर्ण पापं नष्टं कृतवान् वर्तते प्रहेणदोषाय यथोक्तकारिणे तथा च सः शास्त्र अनुसारेण वेद अस्माकं अर्थात् शास्त्रे यत् निगदितं वर्तते तमनुसारेण सः अनुष्ठानं करोति अनुष्ठानं क्रियते सः यथोक्तकारिणे तथा च गुणान्वितायां अनेन शब्देन किं ग्रहीतव्यं वर्तते यत् मया पूर्वम् उक्तम् अधिकारी विषये काम्यकर्माणि निषिद्ध त्यक्तानि तत् सम्पूर्णं मया उक्तं तत् सर्वं गुणं तस्यान्तर्गते स्यात् अन्यः तस्य अनुगुणं कुर्यात् अतः अस्य भावः वर्तते गुणान्वितायानुगताय सर्वदा प्रदेयमेतत् सकलं मुमुक्षवे। तदा उच्यते यत् एतानि गुणानि युक्तानि यः पुरुषः वर्तते सः पुरुषः यदा मनसि मोक्षस्य इच्छा क्रियते चेत् सः अधिकारी वर्तते वेदांत सारस्य अयं भावः वर्तते। अनन्तरं वर्तते विषयः तत्र विषयः किं वर्तते जीव ब्रह्म ऐक्यम् यथा जीव ब्रह्म ऐक्यम् अर्थात् अस्माकं वेदांत संपूर्ण वेदांत शास्त्रस्य तात्पर्यं वर्तते जीव ब्रह्म ऐक्यम् आत्यांतिकं वर्तते अर्थात् यत् तस्य नष्टं न भवति अर्थात् सर्वस्मिन् त्रिकाल संपूर्ण काले सः आत्यांतिक जीव ब्रह्म ऐक्यं वर्तते एकता स्वरूपं वर्तते सः विषयः वर्तते। अनन्तरं वर्तते विषयः
जे अधिकारी विशेष सम्बन्धः किं वर्तते लिखितं वर्तते तदैक्य प्रमेयस्य तत्प्रातिपदिकोपनिषत् प्रमाणस्य बोध्यबोधकभावलक्षणः एव स्वरूपं वर्तते अर्थात् भावः अयं वर्तते यत् जीव ब्रह्म ऐक्यं वर्तते तस्य कृते यत् प्रति उपनिषद अथवा प्रमाण माध्यमेन अस्माभिः तस्य सिद्धिर्क्रियते अर्थात् प्रातिपदिकोपनिषद अनेन मध्ये यद् बोध्यबोधक भाव जन्य जनकत्व भाव संबंधः भवति तादृशम् एव बोध्यबोधक भाव अस्माकं शास्त्रे ऐक्यत्व विषये लिखितं वर्तते अनन्तरं वर्तते प्रयोजनं प्रयोजनं किं वर्तते यदा प्रयोजनं तु तदैक्य प्रमेय गतज्ञान निवृत्ति अर्थात् अस्माकम् अन्तरे ऐक्यत्व विषये यानि अज्ञानानि सन्ति अर्थात् बहवः बहूनि अज्ञानानि अस्माकं पुरतः समागच्छन्ति यदा ऐक्यस्य विषयः वयं पठामः अथवा चिन्तयामश्चेत् तदानीं बहवः बहूनि अज्ञानानि समागच्छन्ति तेषां निवृत्ति अर्थात् तेषां परिष्काराय एव वेदान्तसारस्य प्रमुखं प्रयोजनं वर्तते यदा विषयः जीवब्रह्मैक्यं तथा च बोध्यबोधकभावलक्षणः इति सम्बन्धः वर्तते यस्य वेदान्तसारस्य तथा च प्रयोजनं वर्तते यत् अस्माकं मध्ये ऐक्यत्व विषये यानि अज्ञानानि सन्ति तेषां निराकरणाय अस्माकं वेदान्तसारस्य प्रमुखं लक्ष्यं भवति प्रमुखं प्रयोजनं वर्तते इति उक्त्वा विरमामि धन्यवादाः धन्यवादाः महोदयाय इदानीम् अग्रिमा प्रवक्त्री वर्तते सुश्री प्रज्ञा त्रिपाठी ते स्वकीयं विषयं प्रस्तौतु इति यहाँ पर उपस्थित अतिथि महोदय को मेरा सादर प्रणाम और बाकी सभी सम्मानित जनों को मेरा सादर नमस्कार। कोई भी त्रुटि हो तो उसके लिए पहले से ही क्षमा प्रार्थी हूँ। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। उद्यम यानी परिश्रम करने से ही सारे कार्य सफल होते हैं, सारे कार्य सिद्ध होते हैं। जैसे सोए हुए सिंह के मुख में स्वयं हिरण प्रवेश नहीं करता है। आज का मेरा विषय है अभ्यास और वैराग्य। भारतीय दार्शनिक परंपरा में आत्म कल्याण और मोक्ष की दिशा में अग्रसर होने हेतु दो प्रमुख साधन माने गए हैं, अभ्यास और वैराग्य। पतंजलि के योग सूत्र में कहा गया है, अभ्यास वैराग्याभ्याम तन्निरोधः। ये दोनों न केवल एक आध्यात्मिक जीवन के आधार स्तंभ हैं, बल्कि मानव की चित्त वृत्तियों के नियंत्रण, आत्म विकास और परम शांति की मार्ग की ओर ले जाने वाले दो सहचर भी हैं। आगे हम इस समझने का प्रयास करेंगे कि अभ्यास और वैराग्य को पतंजलि की पातंजल योग दर्शनम में कल्याण वाहिनी और मोक्षाभिमुखी धारा क्यों समझा जाता है। पहला बिंदु है अभ्यास। अभ्यास यानी अनुशासित साधना की धारा। अभ्यास का अर्थ होता है निरंतरता के साथ किसी साध्य की ओर प्रवृत्त रहना। यह केवल क्रिया नहीं, एक मानसिक अनुशासन भी है। योग सूत्र में कहा गया है, यत्नोभ्यास तत्र स्थितौ यत्नोभ्यासः, अर्थात चित्त की एकाग्रता में स्थिरता हेतु किया गया यत्न ही अभ्यास है। अभ्यास का सामाजिक और आत्मिक प्रभाव भी है। अभ्यास व्यक्ति के भीतर संयम, धैर्य और अनुशासन का निर्माण करता है। यह मानसिक विक्षेपों को कम कर चित्त की स्थिरता में सहायक होता है। अभ्यास न केवल मोक्ष की दिशा में उपयोगी है, बल्कि दैनिक जीवन में कल्याणकारी मूल्य भी स्थापित करता है, जैसे अहिंसा, धैर्य, ब्रह्मचर्य, सत्य आदि। अगला बिंदु है वैराग्य। वैराग्य यानी त्याग और विवेक की चेतना। वैराग्य को पतंजलि योग सूत्र में इसका ऐसा परिभाषित किया गया है कि दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम, अर्थात दृश्य और श्रुत विषयों के प्रति तृष्णा का त्याग करना ही वैराग्य कहा गया है। मतलब भोग विलास और जो भी हमारे दृश्य और श्रुत विषय हैं जिनके प्रति हमारी इच्छाएं होती हैं, उनका त्याग करना ही वैराग्य होता है। वैराग्य के प्रभाव
वैराग्य भोग के बंधन से मुक्ति की ओर ले जाता है। वैराग्य साधक को मानसिक रूप से मानसिक हल्कापन और आत्मिक स्वाधीनता प्रदान करता है। यह मोक्ष की ओर उठाया गया पहला गंभीर कदम है, जहाँ मन भौतिक सुखों से परे हो जाता है, भौतिक भोगों से परे हो जाता है। आगे अभ्यास और वैराग्य को परस्पर पूरक कहा जाता है, जिसमें संतुलन की आवश्यकता होती है। अभ्यास बिना वैराग्य अंधा है और वैराग्य बिना अभ्यास निष्फल होता है। जैसे जैसे पक्षी के दो पंख, एक के बिना उड़ान संभव नहीं। गीता में भी इसका दृष्टिकोण है। जैसे भगवत गीता के 6ठे अध्याय में श्री कृष्ण कहते हैं, असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अर्थात मन को अभ्यास और वैराग्य के द्वारा ही वश में किया जा सकता है। दूसरी ओर वैराग्य का या विरक्ति का अर्थ है अनावश्यक इच्छाओं और भौतिक आकर्षणों से मन को परे हटा लेना। वर्तमान समय में हम देख रहे हैं जिसकी हमें युवा पीढ़ी को ज्यादा जरूरत होती है वैराग्य की, जिसका हम पालन नहीं करते हैं, इस मार्ग की ओर हम अग्रसर ही नहीं होते हैं। जब मन इधर उधर भटकने लगे, कभी सोशल मीडिया जो कि आजकल का हमारा सबसे प्रसिद्ध फेमस टाइम पास होता है, तो कभी सोशल मीडिया, कभी मनोरंजन, कभी आलस्य, तब वैराग्य ही वह शक्ति है जो हमें याद दिलाता है कि हमारा लक्ष्य क्या है, हमारी क्षमताएं क्या हैं। यह हमें बाहरी प्रलोभनों से बचाकर आत्मिक और बौद्धिक उन्नति की ओर अग्रसर करता है। वर्तमान समय में जहाँ ध्यान भटकाने के माध्यम अनेक हैं, वहाँ अभ्यास और वैराग्य और भी अधिक आवश्यक हो गए हैं। यदि हम इन दोनों को अपने जीवन का हिस्सा बना लें तो कोई भी लक्ष्य दूर नहीं रह सकता। आगे सर्व आवश्यक बिंदु ये कि इनको कल्याण वाहिनी और मोक्षाभिमुखी धारा क्यों कहा जाता है, जिसमें सामाजिक कल्याण का साधन पहला बिंदु है। तो अभ्यास और वैराग्य व्यक्ति को लोभ, द्वेष, अहंकार से मुक्त कर समाज में सह अस्तित्व, करुणा और शांति का प्रसार करते हैं। वैराग्य के बिना कोई भी सत्ता या व्यक्ति न्यायप्रिय नहीं हो सकता और अभ्यास के बिना कोई भी आत्म सुधार संभव नहीं है। मोक्षाभिमुख प्रवृत्ति में ये कहा गया है कि अभ्यास साधक को चित्त की एकाग्रता और समाधि की ओर ले जाता है। वैराग्य आत्मा को संसार के मोह से हटाकर परमात्मा अलग कर आत्मा और परमात्मा के योग की स्थिति तक पहुंचाता है। अंत में निष्कर्ष में बस इतना ही है कि अभ्यास और वैराग्य दो ऐसी धाराएं हैं जो व्यक्ति को अंतर्मुखी बनाती हैं और जीवन को सत्यम शिवम सुंदरम की ओर अग्रसर करती हैं। ये दोनों न केवल मोक्ष के साधन हैं, बल्कि इस जीवन में भी एक उच्चतर नैतिक, मानसिक और सामाजिक स्थिति की ओर प्रेरित करते हैं। जब साधक इन दोनों को साध लेता है, तब वह न केवल अपना कल्याण अपितु समग्र समाज का कल्याण करके समाज के लिए प्रेरणा बनता है। अंतिम में यह प्रश्न उठता है कि वर्तमान समय में अभ्यास और वैराग्य इतना आवश्यक क्यों हो जाता है और इसका पालन कैसे करें। तो जैसा कि हम जानते हैं, हमारे आसपास ध्यान भटकाने के लिए या फिर हमारे भोग और तृष्णाओं की पूर्ति के लिए बहुत सारे साधन हैं। तो उन सब से हटने के लिए ही हमारे वर्तमान समय में इसका पालन अति आवश्यक हो जाता है, जिसके लिए कुछ छोटे छोटे बिंदु हैं जिनका हम पालन करके अभ्यास और वैराग्य को अपने जीवन में उतार सकते हैं। तो पहला तो है नियमित दिनचर्या का पालन। सबसे पहला इसमें बिंदु ये होता है कि समय से जागरण हो और समय से सोना। जैसे कि अभी सब कुछ उल्टा हो रहा है, ज्यादातर लोग रात्रि में जागरण करते हैं और सुबह से सोना प्रारंभ करते हैं। तो ये पहला बिंदु और आवश्यक बिंदु है। अगला है डिजिटल वैराग्य। ये अभी की वर्तमान समय की समस्याओं को देखते हुए ये बिंदु रखा गया है, क्योंकि इसको पालन करने का बहुत बड़ा आसान और सरल तरीका है कि हम 1 घंटा प्रतिदिन या फिर 2 घंटा या सप्ताह में 1 दिन डिजिटल उपकरणों से खुद को दूर रखें, उनका हम प्रयोग ना करें। तो ये हमारा ये बिंदु है जिससे हम वर्तमान में अभ्यास और वैराग्य का पालन कर सकते हैं। अगला है कि हमें संगति पर विशेष ध्यान देना चाहिए कि हम किस संगति में हैं, कैसे वातावरण में हम रह रहे हैं। अगला सबसे आवश्यक ये कि असफलताओं से घबराना नहीं चाहिए। असफलताओं को अपने जीवन का हिस्सा समझना चाहिए, उन्हें अभ्यास का हिस्सा मानना चाहिए।
असफलता हमें हार की ओर प्रेरित नहीं करता, ये हमें जीत की ओर ही अग्रसर करने का एक सुझाव होता है। अगला और अंतिम, योग और ध्यान का सहारा लें। जैसा कि पतंजलि के योग दर्शन में पूरा इसी बात पे विशेष ध्यान दिया गया है कि योग और ध्यान को हम कैसे अपने जीवन में उतार सकते हैं, कैसे इनका पालन कर सकते हैं। तो ये कुछ बिंदु हैं जिनसे हम अभ्यास और वैराग्य का पालन अपने जीवन में करके अपने जीवन के साथ साथ बाकी हमारे जो आसपास जो लोग हैं, जो समाज के लोग हैं, उनका कल्याण कर सकते हैं। धन्यवाद, नमस्कार। धन्यवादाः सुश्रियै प्रज्ञायै। सम्प्रति अन्तिमः प्रवक्ता श्री शिखरशुक्लमहोदयः विनिवेद्यते। स्वकीयं विषयं किञ्चित् संक्षेपेण प्रस्तूयतामिति समयाभावात्। श्री शिखरशुक्लमहोदय। लक्ष्मण जी, मैं कह रहा अहं कथयामि यत् समयाभावकारणात् असौ संक्षिप्य वदेत् इति मत्पक्षतः नास्ति। यतोहि सर्वाभ्यः यदि यावत् शक्यं समयः प्रदत्तः तर्हि एतस्मै अपि दीयतां। मम कृते समयाभावः नास्ति। यदि भवान् इच्छति यत् समयाभावः भवत्पार्श्वे अस्ति तर्हि यथोचितं क्रियताम्। नैव श्रीमदीय समयाभावः इति विचिन्त्य मया इदम् उक्तं। तथा चिन्ता नास्ति, यतोहि प्रारम्भात् एव कालस्य तथा पालनं न स्यात् तर्हि अयं यथा कालं समापयेत्। अस्तु। ओम्। आम्, सर्वेभ्यो नमो नमः। श्रीखरः प्रार्थ्यताम्। प्रणामः सर्वे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। सर्वेभ्यो सश्रद्धं वाक्पुष्पाञ्जलिं विनिवेद्य स्वतो वक्ष्यमाण वरप्रत्याहारविषयम् उररीकृत्य मनाक् प्रस्तोतुमीहे। श्रीमता भट्टोजिदीक्षितेन माहेश्वरसूत्राणां निर्देशनक्रमे तत्र उक्तं इति माहेश्वराणि येषां मन्त्यायितः लणस्तेकारस्य हकारादिष्वकार उच्चारणार्थः इति। तत्र तत्र सिद्धि प्रत्याहार मतं महोदय, शिखर महोदय, तुल्य ध्वनिः न श्रूयते। आमाम्। इदानीं आयाति वा? ध्वनिः आयाति वा? इदानीं श्रूयते। यदि दृश्यान्तनं विनग्धमपि स्यात् आम् तर्हि वरं चिन्ता नास्ति। ध्वनिः श्रूयताम्। किमस्ति तत्र तुल्यास्य प्रयत्नं सवर्णमिति सूत्रे मिथः इति वार्तिकं वर्तते। तेन वार्तिकपरः इति सूत्रेण रपरत्वं स्यात् ऋकारस्य लपरत्वं वक्ष्यामि इति। अस्य भाष्यवचनस्य किं व्याख्यातं वर्तते। ईदृशी यत् सिद्धिः। इदानीम् आयाति वा? रप्रत्याहारः सिद्धि, रप्रत्याहारस्य सिद्धिर्भवति।
इदं मतं कैयटाचार्याणां मतं वर्तते। इदानीं दीक्षितमतं किम् अस्ति, लणसूत्रे कारश्च इत्यत्र लणघटक प्रतिज्ञया उपदेशे जनुनासिक इत्यनेन सूत्रेण इत्संज्ञायाम् आदिरन्त्येन सहेता इत्यनेन सहाय्येन रप्रत्याहारस्य सिद्धिः भवति। तत्र अस्मद् लघुशब्देन्दुशेखरकारः श्रीनागेशः मतमिदं न स्वीकरोति। किमर्थमिति चेत् यदि हि रप्रत्याहारः स्यात् तदानीं अतोल् रान्तस्य इति सूत्रे पाणिनिर्लकारं नोच्चारयेत्। किमर्थमिति चेत् यदि अतो रान्तस्येव इत्येवं सूत्रं स्यात् तदानीं रप्रत्याहारेणैव लकारस्य ग्रहणं स्यात्। अतः तत्र किञ्च तत्र अतोल् रान्तस्य इत्युक्तं, रान्तस्य इति तु नोक्तं, तेन ज्ञायते यत् रप्रत्याहारः न भवति इति। अन्यत् एवमेव वर्तते यत् यणपद बहुषु यणपद घटितेषु सूत्रेषु इको यणचि इत्यादि सूत्रेषु यण इति उक्तिः मास्तु, तत्र यप्रत्याहारेणैव यण इत्यस्य बोधः स्यात्। तत्र लण लकार आदिरन्त्येन सहेता, तत्र आदिरन्त्येन सहेता साहाय्येन यप्रत्याहारः एव स्यात्। तत्र यण इति पृथक् उक्तिः मास्तु। तत्र इको यणचि इति सूत्रेषु यण इत्यस्य पाठः विद्यते, अतः एव ज्ञायते यत् रप्रत्याहारः न भवति इति। अन्तिमं वर्तते यत् भाष्यकारस्य वचनम् अस्ति, अनुबन्धे अच प्रत्याहारे अनुबन्धानां ग्रहणं न भवति। यथा अच प्रत्याहारे आयु रिल्रि एओ ऐयौ इत्यादि अच इत्यादि प्रत्याहारे रिल्रिक् इत्यत्र ककारस्य, अयुण् इत्यत्र णकारस्य ळकारस्य इत्येतेषाम् अनुबन्धानां ग्रहणं न भवति। किमर्थम् इति तत्र हेतुः प्रदर्शितं वर्तते। आचाराद् अप्रधानत्वात् लोपश्च बलवत्तरः इति। आचारात् नाम आचारेण तथा व्यवहृतम्, अतः एव आचारात् तत्र वर्तते। तत्र आचारात् अप्रधानत्वात् तत्र आदिरन्त्येन सहेता इत्यत्र इता इत्यत्र अप्रधाने तृतीया वर्तते। तस्मात् तत्र अनुबन्धानाम् अप्रधानत्वात् तत्र अच प्रत्याहारे ग्रहणं न भवति। अन्तिमः हेतुः वर्तते लोपश्च। तत्र चकारः एव पञ्चम्या द्योतकः वर्तते। अजय इति तेषां किमपि शङ्का अस्ति, काचित् शङ्का तत् भवतु, तत् अन्तिमे भवतु इति भवान् वदतु। आचारात् प्रधानत्वात् इत्युक्ते हरि ओम् हरि ओम्। ओम् अग्रजः, आचारात् प्रधानत्वात् इत्युक्ते अर्थं कृपया स्पष्टं कुरु। आमाम्। आचारात् नाम पाणिनिराचार्यैः तथा व्यवहारः कृतः वर्तते। स्पष्टम् अभवत् वा? विषयः स्पष्टः जातः वा? यदा शिखर शुक्लस्य व्याख्यानं भवति तदा सततं तस्य एव व्याख्यानं स्यात्। मध्ये कश्चिदपि न स्यात् प्रत्यवायः। भवान् वदतु, पुनः सततं वदतु भवान्। तत्र किमासीत्?
आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इत्यत्र लोकश्च बलवत्तरः। लोपश्च इति हेतौ अव्यापकत्वापत्ति नामक दोषः समापतति। तत्र अव्यापकत्वापत्तिः किमर्थं भवति इति चेत् यत् आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इत्यत्र हेतौ पञ्चमी वर्तते। यदा हेतौ पञ्चमी भवति तदानीं तत्र किमपि व्याप्तिः भवति। यथा धूमात् इति वर्तते क्वचित् यत्र यत्र धूमः यत्र यत्र धूमस्तत्र तत्र अग्निः इति व्याप्तिः भवति। तथैव यत्र यत्र तेन किं भवति, यत्र यत्र अनुबन्धत्वं तत्र तत्र लोपशास्त्रीय उद्देश्य तस्य लोपः इति लोपशास्त्रीयोद्देश्यतावच्छेदकाक्रान्तत्वं स्यात् इति व्याप्तिर्भवति। तच्च व्याप्तिः इत्संज्ञा योग्यत्वम् इति तथा त्वम् स्वीप्तिर्भवति। यतोहि महोदय तदा जनुनासिक इति प्रवृत्तिः ध्वनिः न स्पष्टा वर्तते। अत्र हरि ओम् हरि ओम्। ध्वनिः आयाति वा? यदा भवान् एतत् पृच्छति यत् ध्वनिः आयाति तदा एव आयाति। मध्ये मध्ये ध्वनिः मध्ये मध्ये न आयाति, मध्ये मध्ये न श्रूयते अस्माभिः। यतोहि अहं ग्रामे अस्मि। उपसंह्रियताम् इदानीम् उपसंहारः स्यात्। तत्र अतः अव्यापकस्मात् क्रियते, अतः प्रत्याहारः भवति इति सिद्धं भवति। अस्तु, धन्यवादाः महोदयाय श्री शिखराय। सम्प्रति अवसरः श्रीमताम् अध्यक्षवर्याणां भाषणस्य। इदानीं श्रीमन्तः अध्यक्षवर्याः विनिवेद्यन्ते यत् स्वकीयभाषणेन अस्मान् आप्लावयन्तु इति। श्रीमन्तः अध्यक्षवर्याः। धन्यवादाः। मम तथा भाषणं न स्यात्, यतोहि अध्यक्षस्य न तु धी भवति नैव च अक्षिणी भवतः, अतः एव सः अध्यक्षः उच्यते। एवं परिहासवशादहं कथयामि। परिहासविजल्पितं सखे परमार्थेन न गृह्यतां वचः। वस्तुतस्तु अध्यक्षस्य काचित् मर्यादा भवति, सः शृणोति, बहु सम्यक् प्रकारेण टिप्पणीं लिखति, पुनश्च तत् कथयति। अहम् एतं कार्यक्रमं निशम्य अत्यन्तं मोदं वहामि। लक्ष्मणेन अहं प्रचोदितः अत्र अध्यक्षपदव्यै। मया च एतस्य आज्ञा, यतोहि अयं मे नुजः वर्तते, अतः एतस्य निवेदनं प्रार्थनां वाङ्गीकृत्य मया इदं विज्ञापनं मदीयम्। एतद् अनुमतं। पुनश्च अद्यतनकार्यक्रमः अत्यन्तं गरीयान् वर्तते, यतोहि अत्र श्री अडिग्य मणवालन्
इत्यनेन विदुषा बालविदुषा बहु सम्यक् प्रकारेण भाट्टदीपिकाविषयम् आश्रित्य तत्र वैश्वानराधिकरणम् आश्रित्य बहु सम्यक् प्रकारेण प्रतिपादितं। भवता एवं कथितमासीत् यत् भाषा कीदृशी वर्तते तद्विषये त्रुटयः स्युः यदा तर्हि ताः बोद्धव्याः। तर्हि एतस्य जनस्य श्री अडगिय मणवालन् इत्यस्य जनस्य भाषा अत्यन्तं परिशुद्धा, तस्य प्रतिपादनशैली अपि अत्यन्तं रमणीया आसीत्। असौ जनः मया बहु वर्धाप्यते, यतोहि मया मीमांसादर्शनस्य नाध्ययनं कृतं। तर्हि मया विषयस्य ज्ञानं यतोहि मत्पार्श्वे नास्ति, तर्हि अहं तद्विषये किमपि प्रतिपादयितुं न प्रभवामि। परं मया यत् श्रुतं तद् बहु सम्यक् प्रकारेण श्रुतं, मम ज्ञानं तेन जनेन वर्धितं। तर्हि तस्मै बालविदुषाय भूयांसि धन्यवचांसि अभिनन्दनानि च। असौ विजयी स्यात्, एतस्य आयतिः अत्यन्तं समुज्ज्वला स्यात् इति शुभकामाः तस्मै। पुनश्च शिवम् ओझा इत्यस्य पर्यायः एव न अत्र उपस्थितिं गतः। रत्नेश दुबे इत्यनेन जनेन बहु सम्यक् प्रकारेण अनुबन्धचतुष्टयस्य सविस्तरं प्रतिपादनं कृतम्। अनुबन्धविषयस्य का व्युत्पत्तिः, अनुबन्धशब्दस्य व्युत्पत्तिः का अस्ति, वेदान्तदर्शने अनुबन्धचतुष्टयस्य का अवधारणा इति सम्यक् प्रकारेण तेन प्रत्युपादि। पुनश्च अहं तस्य जनस्य भाषाविषये किमपि वच्मि। प्रायेण एका कारिका अस्माभिः व्याकरणनये श्रूयते, संहितैकपदे नित्या, नित्या धातुपसर्गयोः, नित्या समासे, नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति। तर्हि एतेन प्रायेण क्वचित् क्वचित् समासे सन्धिर्न कृतः। यथा दर्शन अनुसारेण, दर्शनानुसारेण, दर्शनानुगुणम् एवं कथयितुं शक्यते। अथापि क्वचित् लिङ्गज्ञानमपि स्यात्। यथा एते वेदाङ्गानि स्यात्, वेदाङ्गान् न स्यात्। पुल्लिङ्गे नास्ति, नपुंसकलिङ्गे अस्ति। त्यागः करोति, त्यागं करोति, त्यागं करणीयं, त्यागः करणीयः। कल्मषविषये यदा समासः प्रतिपादितः नितान्त तत्र निर्गतनिखिलकल्मषतया, तर्हि यस्मात् इति, यतोहि निर्गतविषये यस्मात् इत्यस्य भवेत्। पुनश्च अज्ञानता उत स्यात्, अज्ञानम् एव पर्याप्तं। तल् प्रत्यययोजनस्य नास्ति आवश्यकता। तेषां प्रति, तान् प्रति इति केचन मया शब्दाः दृष्टाः, श्रुताः, ते च मया बोधिताः। पुनश्च एकम् अन्यदपि विषयं ब्रवीमि। अन्यदपि अत्र पदम् अहं कथयामि यत् निगृहीतस्य, निगृहीतस्य कथं स्यात्, निगृहीतस्य, यतोहि तत्र गकारः, गकारोत्तरवर्ती ऋकारः वर्तते, तत्र संयोगः नास्ति। संयोगः नास्ति, अतः तत्र संयोग परकारणात् बलाघातोऽपि न स्यात्। संयोगे गुरु इति सूत्रस्य प्रवृत्तिर्न स्यात् तत्र। तर्हि निगृहीतस्य इत्येव सुवचम्, निगृहीतस्य इति न साधु। बहु सम्यक् प्रकारेण अभिभाषितं रत्नेश दुबे वर्येण। तेन जनेन विस्तृतोपि विषयः संक्षिप्यरीत्या बहु सम्यक् प्रकारेण प्रतिपादितः। तर्हि तस्मै जनाय भूयांसि वर्धापनानि, अभिनन्दनानि, शुभकामाः। भवान् बहु सम्यक् भाषते। एतस्य जनस्य भाषणं राजनैतिकं भाषणम् अथवा वादविवादोपयोगि भाषणमस्ति। एतस्य तथाविधः प्रभावः अस्माभिर्दृष्टः। यथा भाषणप्रतिस्पर्धाः भवन्ति, तासु प्रतिस्पर्धासु अयं स्वाभाविकरूपेण विजयी स्यात्, यतोहि एतस्य जनस्य प्रतिपादनशैली तथाविधरूपेण प्रभावयति जनान्, उद्घाटयति विषयान्, बोधयति भावान्। जनान् तथाविधरूपेण असौ प्रभावयति, यतोहि स्वयम् एव असौ प्रतिष्ठां
तत्र स्थापयति, स्वकीयामेव यशः तत्र स्थापयितुं प्रभवति। पुनश्च एतदग्रे प्रज्ञा त्रिपाठी इत्यनया, बहुत अच्छा इन्होंने बोला प्रज्ञा जी ने, मेरी मातृभाषा हिंदी है और संस्कृत मैंने थोड़ी थोड़ी सीखी, तो इसीलिए अब मैं हिंदी में बोलूँगा क्योंकि प्रज्ञा जी ने हिंदी में बोला था। तो प्रज्ञा जी ने अच्छा बोला, इनका विषय बड़ा अच्छा है, अभ्यास और वैराग्य पर इन्होंने बोला। और आपने जो मंगलाचरण किया, उद्यमेन ही सिद्ध्यन्ति, बहुत बढ़िया मंगलाचरण आपने चुना। और वो मंगलाचरण यह बता रहा था कि आप अभ्यास और वैराग्य के उद्यम को यहाँ स्थापित करने वाली हैं, और आपने उसको बहुत अच्छे से स्थापित भी किया। और अभ्यास और वैराग्य के विषय में आपने काफ़ी अच्छी बात कही, और मैं ऐसा मानता हूँ कि आप पर वैराग्य और अपर वैराग्य को भी अगर परिभाषित करते, पर उसमें समय ज़्यादा लग जाता, पर वो काफ़ी अच्छा आपने प्रस्तुत किया। और अगली बार से अगर आप प्रस्तुत करें तो मेरा ये छोटा सा निवेदन है कि आप पहले उसको अनुवाद कर लें संस्कृत में, उसको कई बार पढ़ लें, रट लें, अथवा न रटें तो उसको देखकर ही पढ़ लें, तो उससे आपका संस्कृत भाषणाभ्यासोऽपि भवतीनां भविष्यति। यतोहि अयं मञ्चः संस्कृतसम्भाषणस्य कृते गरीयान् वर्तते। तर्हि वाग्वर्धिनी सभा या वर्तते, तत्र संस्कृतभाषा माध्यमेन एव यदि प्रस्तुतयः स्युः तर्हि एतस्य मञ्चप्रपञ्चस्य प्रतिष्ठा भवेत्। तथापि हिंदी भाषा अपि आर्यभाषा वर्तते, अस्माकं मातृभाषा वर्तते। बहु सम्यक् प्रकारेण भवत्या विषयः प्रतिपादितः, भवत्यै भूयांसि अभिनन्दनानि, शुभकामनानि, पुनश्च वर्धापनानि। आयतिः समुज्ज्वला स्यात् भवत्या। एतदनन्तरं श्रीशिखरशुक्लः लघुशब्देन्दुशेखरमाश्रित्य रप्रत्याहारं प्रत्यपीपदत्। परमनेन जनेन यत्किमपि भाषितं तत् मध्ये मध्ये विघ्नकारणात् अस्माभिर्न श्रुतम्। तर्हि भवतः अपि भाषा अत्यन्तं रमणीया वर्तते, बहु सम्यक् प्रकारेण भवता प्रतिपादनप्रयासः कृतः आसीत्, परं विघ्नबाधाकारणात् अस्माभिः सम्पूर्णतया सातत्येन भवद्भाषणं न श्रुतं। तत्कृते टिप्पणी अपि तथाविधरूपेण सम्यक् प्रकारेण अस्माभिः कर्तुं न शक्यते। अहं मन्ये यत् अध्यक्षरूपेण यत्किमपि मया प्रस्तोतव्यमासीत्, मया अत्र उपस्थापितं, लक्ष्मणमहोदयाय भूयांसि धन्यवचांसि यत् अनेन विदुषा अयं जनः यः आधुनिकरीत्या एव संस्कृतं पठितवान् वर्तते, येन परम्परया तथा विधिरूपेण संस्कृतस्य अध्ययनं न कृतम्, असौ अपि जनः अनेन तथा परिभावितः यथा अयं विद्वत्सु शास्त्रीयपण्डितेषु ये जनाः परम्परया संस्कृतं पठन्ति, परम्परया शास्त्राणि पठन्ति, तेषु असौ जनः आकारितः। तत्कृते अहम् आधमरणीयम् उररीकरोमि। ममापि ज्ञानम् अत्र वृद्धिमुपागात्, मया बहु किमपि भाट्यदीपिकातः श्रुतं, मम अत्यन्तं रुचिः संवर्धिता, अहम् अत्यन्तं मोदम् अनुभवामि, अमन्दमानन्दम् अहम् अनुभवामि। भवतेऽपि धन्यवादाः। श्रीमते रामानुजाय स्वामिने नमः इति उक्त्वा वचोविस्तरात् मया विरम्यते। धन्यवादाः, प्रणामाः। प्रणामाः। सम्प्रति येषां सान्निध्ये सभेयं सम्पन्नतामलभत् तेषां श्रीमताम् अध्यक्षवर्याणां चरणारविन्दयोः मदीयाः प्रणतितयः पौनः पुण्येन विलसन्तु। अथ च तेभ्यो भृशं धन्यवादाः। व्यस्ततापूर्णजीवने अस्मै केन्द्राय प्रदत्तस्वकीयामूल्यसमयाः भूत्वा सभेमां सम्पन्नामकारयन् तेभ्यः प्रवक्तृभ्यः श्रोतृगणेभ्यश्च पुनः पुनः धन्यवादं विज्ञापयामि। एका सूचना वर्तते। अग्रिमा सभा जून मासस्य 25तमे 25 जून मासे वर्तते। आम् आचार्यः। आम्, मम एकम् अन्यदपि निवेदनमस्ति यत् यावन्तः लेखाः, निबन्धाः वा उत वा भाषणानि अत्र प्रस्तुतानि वा, ते सकलेपि
तत्र ते सर्वेपि प्रकाशनीयाः। यतोहि बहु सम्यक् प्रकारेण एतैः भाषणकर्तृभिः बहु सम्यक् प्रकारेण अत्र प्रतिपादनं कृतं। यदि एतैः न लिखितमस्ति तर्हि एतत् श्रुत्वा, यतोहि मन्ये तत्र यूट्यूब् वाहिनी वर्तते, यूट्यूब् चैनल् इति वर्तते, तत्र एतस्य प्रसारणं भवति न वा लक्ष्मण? भवति? तर्हि एतत् श्रुत्वा विलिख्य तत्र सम्प्रति भवति अद्य प्रसारणं भवति अस्य कार्यक्रमस्य? नूनमेव। इदानीं साक्षात् प्रसारणं क्रियते? प्रत्यक्ष प्रसारणं नास्ति, तत्र रेकॉर्ड विधाय अस्तु, भविष्यति, साक्षात् न क्रियते, रेकॉर्डिंग विधाय तत् संस्थाप्यते। वस्तुतस्तु यत्किमपि भाषितं तत् उपलब्धं भविष्यति। स्यात्, उपलब्धं भविष्यति। अस्तु, तर्हि एतद् विलिख्य सज्जीकृत्य अस्मभ्यं नूनमेव भवान् प्रतिदातु। वयं तत्र अर्वाचीन संस्कृत पत्रिकायां प्रकाशयिष्यामः। यतोहि भवतां लेखाः यदि प्राकाश्यं यास्यन्ति तर्हि भवताम् एव तत्र भविष्यति उत्साहवर्धनम्, अस्माकमपि संस्कृतसाहित्ये संस्कृतजगति प्रतिष्ठा भविष्यति, अथ च अस्माकं लेखकाः पाठकाः च वर्धापनं यास्यन्ति इति मे निवेदनं। विचिन्त्य भवान् विमृश्य सूचयतु। नूनमेव। अस्तु, एका सूचना वर्तते समेभ्यः। अग्रिमा सभा जून मासस्य 25तमे 25 जून् मासे मध्ये वर्तते। अत्र विवक्षवः पञ्जीकरणं विधाय वक्तुं प्रभवन्ति। पञ्जीकरण लिंक सूत्रं केन्द्रस्य वाट्सएप चैनल मध्ये अथवा इंस्टाग्राम तस्य बायो मध्ये अथवा अस्य चलचित्रस्य अथवा विगतसभायाः चलचित्रस्य डिस्क्रिप्शन विवरणवाक्ये मध्ये वा तत्र पञ्जीकरण लिंक सूत्रं प्राप्यते। इतरथा मामपि सम्पर्कयितुं शक्यन्ते, अहं सम्पर्कयितुं शक्ये भवद्भिः इत्युक्त्वा सवाणीं विरमामि। इदानीं समाप्तिं प्रति अयं कार्यक्रमः गच्छति। मङ्गलपाठनेन अयं कार्यक्रमः समाप्तिं व्रजेदिति मङ्गलाशासनपरैर्मताचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलं। श्री सत्कृतायास्तु मङ्गलं। श्रीमते रामानुजाय नमः। जयतु संस्कृतम्। ये केषाम् अन्ये जिज्ञासा वर्तते वा? आचार्यः आज्ञापयन्तु। अस्तु अस्तु, सर्वेभ्यो नमांसि। पुनर्दर्शनाय गच्छामि। प्रणामः। शुभरात्रि। शुभरात्रि। नमो नमः। शुभरात्रिः।